ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु अपत्याधिकारप्रकरणे भवामः। अस्य प्रकरणस्य तत्र 14 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः एको गोत्रे इति सूत्रस्थः विचारः कृतः। तत्र एको गोत्रे इति सूत्रं कथम् अपत्यार्थे प्रत्ययपरम्परा या प्राप्ता भवति तस्याः प्रत्ययपरम्परायाः अर्थात् बहूनां प्रत्ययानां निवृत्तिं करोति। अपत्यस्य अपत्यं तस्यापि पत्यं तस्यापि पत्यं नाम गोत्रापत्यादीनि यानि विवक्ष्यन्ते तेषां सर्वेषामपि गोत्रापत्यानां कथनाय एकः एव प्रयोगः पर्याप्तः भवति। तत्र नाम बह्वीः प्रकृतीः स्वीकृत्य बह्वीभिः प्रकृतिभ्यः बहवः प्रत्ययाः विधातव्याः, शब्दगौरवं कर्तव्यम् इति शब्दगौरवः कर्तव्यः इति तत्र अपेक्षा नास्ति। अतः या अनिष्टता प्राप्यमाणा भवति तस्याः अनिष्टतायाः अपि अस्माकं रक्षणं भवति। किञ्च यथा व्यवहारः क्रियमाणः भवति संस्कृतवाङ्मये तस्य व्यवहारस्यापि अन्वाख्यानं भवति। उपगोः अपत्यं तत्र औपगवः, औपगवस्य अपत्यम् औपगवः एव, तस्यापि अपत्यं तस्यापि अपत्यमेव रीत्या अग्रे एकः एव प्रत्ययः तत्र विहितः भवति। एवञ्च तत्र अस्माभिः श्लोकद्वयं यद् विशेषेण अत्र विस्तरेण चर्चितं तस्य मूले या व्याख्या स्वयमेव ग्रन्थकारेण कृता वर्तते तस्याः व्याख्यायाः अपि अस्माभिः समन्वयनं कृतं। किञ्च तत्र इदं ज्ञातं यत् पुत्रः एव अपत्यम् इत्यस्मिन् पक्षे शततमं गोत्रापत्यं यदि अस्माभिः विवक्षितं भवति तर्हि तत्र 99 प्रकृतिभ्यः प्रत्ययोत्पत्तिः अनिष्टा प्रत्ययोत्पत्तिः भवति। यदि तु पुत्रपौत्रात् साधारणाः अपत्यपदवाच्याः इति पक्षः स्वीक्रियते तदा 98 नाम एका प्रकृतिः तत्र न्यूना भवति। पौत्रादारभ्य एव प्रकृतिपरिगणनं भवति। तत्र 98 प्रकृतिभ्यः 98 प्रत्ययाः अनिष्टाः उत्पद्यन्ते। अतः पक्षद्वये अपि तत्र नानाप्रकृतिभ्यः नानाप्रत्ययसम्प्राप्तेः निवारणाय एको गोत्रे इति सूत्रं भवति इति अस्माभिः तत्र ज्ञातं। किञ्च पुत्रपौत्रात् साधारणाः सर्वेपि अपत्ययपदवाच्याः भवन्ति इत्येव भाष्यकारस्य सम्मतः पक्षः अस्माभिः स्वीक्रियते। पुत्रः एव अपत्यरूपः इति पक्षः तु अस्माभिः नैव स्वीक्रियते। तत्र कोशः अस्माभिः उपेक्ष्यते भाष्यप्रामाण्यात् भाष्यविरोधत्वाच्च। एते विषयाः अस्माभिः विस्तरेण पठिताः। तदुत्तरम् एतादृशीमेव व्यवस्थां वक्तुं सूत्रान्तरमपि अस्माभिः पठितं। तस्य
निषेधभागं विहाय नाम तत्सूत्रे यावान् भागः निषेधभागः वर्तते तं निषेधभागं विहाय सूत्रस्य अर्थः तस्य प्रवृत्तिः च उदाहरणे क्व भवति इति विषयः अपि अस्माभिः विस्तरेण पठितः। कुतः इति चेत् तत्र कश्चन निषेधोऽपि खलु उक्तः। सः निषेधः कः इति चेत् अस्त्रियाम् इति। तत् अस्त्रियाम् इत्यस्य अस्माभिः अग्रे विवेचनं करिष्यते, परन्तु अस्माभिः सूत्रार्थः गतपाठे दृष्टः यत् योऽन्यपत्ये गोत्रप्रत्ययान्तात् एव अपत्यप्रत्ययः स्यात् इति। तत्र मूलप्रकृतेः अपत्यप्रत्ययः न भवति एवं खलु। यदि तत्र योऽन्यपत्यं विवक्षणीयं तर्हि नाम मूलप्रकृतेः साक्षात् वयं युवापत्यार्थकं प्रत्ययं कर्तुं नैव शक्नुमः। अथवा अनन्तरापत्यस्य या प्रकृतिः तस्याः प्रकृतेः अपि वयं युवसंज्ञकं प्रत्ययं कर्तुं नैव शक्नुमः। परन्तु गोत्रप्रत्ययान्ता या प्रकृतिः वर्तते तस्याः गोत्रप्रत्ययान्तायाः प्रकृतेः एव अस्माभिः युवसंज्ञार्थकः प्रत्ययः कर्तुं शक्यते इति अस्माभिः तत्र पठितं। नाम गर्गस्य युवापत्यं तत्र विवक्षणीयं यदि तर्हि साक्षात् गर्गशब्दात् प्रत्ययोत्पत्तिः नैव जायते। इति गर्गशब्दादेव प्रत्ययोत्पत्तिः स्यात् तर्हि गर्ग इति अकारान्तः इति कृत्वा अकारान्तात् तत्र अत इय इत्यनेन सूत्रेण इय इति प्रत्ययः स्यात्। स तु प्रत्ययः अनिष्टः भवति। तर्हि तत्र नियमः क्रियते, यदि युवापत्यार्थः अस्माभिः वक्तव्यः तर्हि तत्र नूनमेव गोत्रप्रत्ययान्तादेव अस्माभिः युवापत्यार्थकप्रत्ययः उत्पादनीयः अथवा विधातव्यः इति कश्चन विशिष्टः नियमः तत्र क्रियते। एवञ्च अग्रे गोत्राप्रत्ययान्तः भवति गार्ग्य इति शब्दः। तस्मात् युवप्रत्ययसंज्ञकः प्रत्ययः पक् भवति, यथा गार्ग्यायणः इति प्रयोगः सिद्धः भवति। तद्विषये वयम् अग्रे पठिष्यामः। एतावान् विषयः अस्माभिः गतपाठे पठितः। तस्य स्मरणं नूनम् आवश्यकं। ततः परमेव वयं पौर्वापर्यं मनसि कृत्य अग्रिमं विषयं पठितुं शक्ष्यामः। व्याख्यागता अन्तिमा पङ्क्तिः पाठे इत्थम् आसीत्। तत्र किञ्चन विवेचनं व्याख्यात्रा कृतमासीत्। न चापत्यशब्दः पुत्रे एव रूढः इति पक्षे पञ्चमादौ योनि चतुर्थाद्यपत्यप्रत्ययान्तादेव प्रत्ययः स्यात्, न तु तृतीयवाचि गोत्रप्रत्ययान्तात् इति। तत्र विध्यर्थमेव इदं स्यात्, न तु नियमार्थमिति वाच्यं। पुत्रपौत्रात् साधारणोपत्यशब्दः इत्येव भाष्यसिद्धान्तितत्वात् इति भावः। इति अन्तिमा पङ्क्तिः अथवा अन्तिमः सिद्धान्तः गतपाठस्य अन्ते अस्माभिः पठितः। इतः अग्रे ग्रन्थकारः किं कथयन्नस्ति तत् पश्यामः। नाम आदौ व्याख्यात्रा कथं मूलं प्रति नयन्नस्ति तत् पश्यामः। कथयति स्त्रियां तु न युवसंज्ञा इति। नाम स्त्रीलिङ्गे तु युवसंज्ञा न भवति इति सूत्रार्थः खलु कृतः अस्माभिः दृष्टं। स्त्रियां तु न युवसंज्ञा इत्येव सूत्रार्थः कृतः। तत्र अस्त्रियाम् इति यः निषेधः उक्तः सूत्रे
तस्मात् अयमर्थः लभ्यते इत्यर्थः। कः अर्थः? यत् स्त्रियां युवसंज्ञा न भवति इति। अस्तु, अग्रे किं कथयति व्याख्याता तत् पश्यामः। नाम अयम् अर्थः कथं लभ्यते इति प्रतिपादयन् अस्ति व्याख्याता। कथयति, इह नाम क्व? गोत्राद्यून्यस्त्रियाम् इत्यत्र अस्त्रियाम् इत्यस्मिन् विषये इत्यर्थः। इह अस्त्रियाम् इति योगो विभज्यते, अस्त्रियाम् इति योगविभागः क्रियते। एवं किल? तर्हि सूत्रद्वयं जायते, योगविभागपरम्परा च प्राचीना वर्तते, अस्माभिः पठिता वर्तते, वयं जानीमः। अतः तत्र गोत्राद्यूनि इति एकं सूत्रं क्रियते, अस्त्रियाम् इति सूत्रान्तरं क्रियते। तत्र कथयति, यूनीत्यनुवर्तते। गोत्राद्यूनि इत्यस्मात् यूनि इत्यस्य अनुवर्तनं भवति। उभयमपि प्रथमया विपरिणम्यते। एवं किल? नाम यूनि इति यत्पदं वर्तते तत्, अस्त्रियाम् इति च यत्पदं वर्तते तत्, तदिदं द्वयमपि प्रथमान्ततया तस्य विपरिणामः भवति। कथं भवति? योगविभागसामर्थ्यात् भवति। इष्टसिद्ध्यर्थपरकः योगविभागः इति वयं जानीमः। कथयति, तथा च स्त्री उक्तयुवसंज्ञिका न इति फलितमिति भावः। नाम स्त्री या वर्तते अथवा स्त्रीलिङ्गे विद्यमानं यत् प्रातिपदिकं वर्तते तत् उक्तयुवसंज्ञिका न, नाम तस्याः युवसंज्ञा एव न भवति इति। न संज्ञिका न इति फलितमिति भावः। नाम एतादृशः अर्थः तत्र लभ्यते। अतः एव तत्र उक्तं, स्त्रियां तु न युवसंज्ञा, स्त्रियां युवसंज्ञा एव तत्र न भवति इत्युक्तं। नाम स्त्रीलिङ्गे इत्यर्थः। अग्रे कथयति, न च स्त्रीभिन्ने यूनि गोत्रात् एव इत्यर्थः कुतः नाश्रीयते। एवं किल? नाम एतादृश अर्थकरणे किं स्वारस्यं? वयं साक्षात् एकवाक्येन एव समग्रमपि सूत्रार्थं वर्णयितुं खलु शक्नुमः इति कश्चन पूर्वपक्षः उत्थाप्यते। किमुच्यते? पुनः अवधानेन अवलोक्यतां। न च स्त्रीभिन्ने यूनि गोत्रात् एव, नाम स्त्रीभिन्ने यूनि सति अथवा स्त्रीभिन्नः यः युवा अथवा युवसंज्ञकः कश्चन शब्दः, तस्मात् शब्दात् नाम तादृश नाम युवसंज्ञकस्य प्रत्ययस्य विवक्षायां युवसंज्ञकः प्रत्ययः कर्तव्यः यदि, तर्हि सः गोत्रसंज्ञकादेव कर्तव्यः इति अर्थः कुतः नाश्रीयते इति साक्षात् वक्तुं शक्यते खलु। एवं सति एकवाक्यत्वलाभादिति वाच्यं। नाम एवं रीत्या सूत्रार्थं कृत्वा एकेन एव वाक्येन तत्र वयं सूत्रार्थं वक्तुं शक्नुमः। आदौ गोत्रप्रत्ययान्तादेव युवसंज्ञकः प्रत्ययः भवति, स्त्रियां तु न युवसंज्ञा इति भिन्नतया अन्यद्वाक्यं कृत्वा सूत्रार्थः यः क्रियमाणः वर्तते तस्य किं प्रयोजनं भोः? यतः इदं सूत्रं युवसंज्ञायाः विधानं करोति इति तु नास्ति खलु। इदं तु कथयति यत् युवसंज्ञकः प्रत्ययः गोत्रप्रत्ययान्तात् शब्दात् विधातव्यः। तर्हि यदा एतेन सूत्रेण युवसंज्ञायाः विधानमेव न क्रियमाणं वर्तते, तर्हि स्त्रीलिङ्गे तस्य विधानस्य निषेधोऽपि कुतः उपतिष्ठते?
अतः स्त्रीभिन्ने योनि गोत्रात् तत्र युवसंज्ञकः प्रत्ययः भवति इति एवं रीत्या एव सूत्रार्थलाभः नाम सूत्रार्थः एकेन एव वाक्येन लाघवेन वा कुतः न उच्यते, परन्तु तथा न वक्तव्यम् इति तस्य कृते उच्यमानं वर्तते। न च तथा वाच्यम् इति वचनेन तस्य कृते एवम् उच्यमानं वर्तते। कथयति पञ्चमादिषु युवतिषु प्रत्ययमाला प्रसङ्गात्। यदि भवदुक्तरीत्या इत्थं सूत्रार्थः क्रियते तर्हि पञ्चमादिषु युवतिषु नाम पञ्चमादारभ्य याः युवत्यः वर्तन्ते नाम युवसंज्ञकाः याः विवक्षिताः भवन्ति तासु वक्तव्यासु प्रत्ययमालायाः प्रसङ्गः उपस्थितः भवति। यदि एवं रीत्या सूत्रार्थं कुर्मः, यथा भवता सूत्रार्थः उपरि क्रियमाणः वर्तते। स्त्रीभिन्ने योनि गोत्राद् इत्येव इति यदि अर्थः क्रियते तत् कथं भवति इति अग्रे वक्ष्यते। नाम एतादृशः सूत्रार्थः यदि क्रियते, अपेक्षितः च यः सूत्रार्थः कृतः वर्तते मूले, सः सूत्रार्थः यदि न क्रियते तर्हि का आपत्तिः इति वक्ष्यते। अग्रे कथयति न च एको गोत्रे इति नियमात् तन्निवृत्तिः सम्भवति इति वाच्यं। नाम तत्र स्त्रीभिन्ने योनि गोत्रात् एव युवसंज्ञकः प्रत्ययः भवति इति सूत्रार्थकरणसमये अथवा इति सूत्रार्थे कर्तव्ये एको गोत्रे इति यः नियमः उक्तः इति नियमात् तन्निवृत्तिः सम्भवति इति वाच्यं। नाम तस्य निवृत्तिः नाम प्रत्ययमालायाः निवृत्तिः भवति इति एको गोत्रे इत्यनेन नियमनं कृतं भविष्यति। अतः किमर्थं वाक्यद्वयेन सूत्रार्थः उच्यमानः वर्तते? एकेन वाक्येन स्त्रीभिन्ने योनि गोत्रात् एव युवसंज्ञकः प्रत्ययः भवतु इति एव खलु वक्तुं शक्यते। तथापि न वक्तव्यम् इति उच्यमानं वर्तते। कुतः? युवसंज्ञया गोत्रसंज्ञायाः बाधात् इति। युवसंज्ञा या भवति तया युवसंज्ञया गोत्रसंज्ञायाः बाधः क्रियते। अतः स्त्रियामपि यदि युवसंज्ञा स्यात् तर्हि युवसंज्ञाकारणात् गोत्रसंज्ञायाः बाधः स्यात्। गोत्रसंज्ञा एव यदि न स्थिता तर्हि गोत्रसंज्ञाम् आश्रित्य युवसंज्ञायाः अपि प्रवृत्तिः न भविष्यति। तस्मात् प्रत्येकं प्रकृतेः अनन्तरं विद्यमानायाः प्रकृतेः अपि तत्र प्रत्युत्पत्तिः भविष्यति। सा च प्रत्युत्पत्तिः अनिष्टा। एवं खलु? अतः तत्र स्त्रियां युवसंज्ञा एव न भवति इत्येव व्याख्येयम् इति उच्यते। अग्रे कथयति न च सत्यपि योगविभागे स्त्रियान्न युवप्रत्ययः इति व्याख्यायताम् इति वाच्यम्। एवं खलु? न च सत्यपि योगविभागे नाम योगविभागः क्रियमाणः वर्तते। स्त्रियान्न युवप्रत्ययः नाम स्त्रीलिङ्गे न युवप्रत्ययः इति व्याख्यायतां नाम एतादृशी व्याख्या कर्तुं शक्यते। स्त्रियां युवसंज्ञा एव न भवति इति खलु सूत्रार्थः कृतः। स्त्रियां तु न युवसंज्ञा इत्युच्यते। ततः कुतः उच्यमानम् अस्ति? तत्र सत्यपि योगविभागे स्त्रियान्न युवप्रत्ययः इत्युच्यताम्। संज्ञायाः निषेधेन किं? प्रत्ययस्य निषेधः एव उच्यताम् इत्येवं रीत्या व्याख्यायताम् इत्यपि न वक्तव्यम् इति उच्यमानम् अस्ति तस्य कृते। कुतः एवं न वक्तव्यम्? अग्रे कथयति गोत्रप्रत्ययेन युवत्यभिधानानापत्तेः इत्यरम्। नाम गोत्रसंज्ञकः यः प्रत्ययः वर्तते तेन गोत्रसंज्ञकेन प्रत्ययेन युवति अभिधान अनापत्तेः इत्यरम्। नाम युवतीनाम् अभिधानं न गम्येत। युवतीनां नाम युवत्यः याः वर्तन्ते तासाम् अभिधानमेव तत्र न गम्येत। एवं किल? नाम तत्र
नाम यद्यपि योसंज्ञा स्त्रियां न भवति सत्यं, परन्तु चतुर्थे पञ्चमे षष्ठमे सप्तमे अष्टमे स्थाने याः वर्तन्ते युवत्यः तासाम् अथवा स्त्रियां विद्यमानाः याः वर्तन्ते अपत्यरूपाः, तासां तत्र अपेक्षितस्य रूपस्य उपलब्धिः न स्यात्, अनिष्टता स्यात्। अतः एवमपि वक्तुं न शक्नुमः। अस्तु, अत्र विवेचनं कृतं व्याख्यात्रा। अस्माभिः तत्र इदानीं मूले ये प्रयोगाः कृताः, नाम मूले यः सूत्रार्थः उक्तः, यच्च उदाहरणं प्रदत्तं तद्विषये पठनीयं। नाम सूत्रस्य यदुदाहरणमस्ति तस्य एकवारं ज्ञानं कर्तव्यं, नाम सिद्धिः कर्तव्या ग्रन्थक्रमानुरोधेन। ततश्च तत्र स्त्रियां युवसंज्ञायाः यः निषेधः उक्तः तस्य निषेधस्य अपि अस्माभिः तत्र प्रयोजनम् उदाहरणमुखेन द्रक्ष्यते। तस्य निषेधस्य प्रयोजनम् उदाहरणं, नाम यः निषेधः सूत्रे योगसंज्ञायाः प्रतिपाद्यमानः वर्तते योगविभागबलात्, तस्य निषेधस्य तत्र प्रयोजनम् अपि अस्माकं स्पष्टं भविष्यति उदाहरणद्वारा। उदाहरणे प्रयोजनं दृष्ट्वा पुनः यदि सकृत् भवन्तः व्याख्यानं पठिष्यन्ति तर्हि कुतः यन्निषेधः, कश्च विषयः अत्र व्याख्यात्रा, कथञ्च विषयः व्याख्यात्रा अत्र प्रतिपादितः इत्यस्यापि विषयस्य स्पष्टता भवति। एवं किं कथयति अग्रे पश्यन्तु। गर्गस्येति मूले पश्यन्तु। गर्गस्य युवापत्यं गार्ग्यायणः इति एवं किल कथयति। गर्गस्य पञ्चमादौ यूनि गार्ग्यशब्दात् गोत्रे ञञन्तात् फकि गार्ग्यायणः इति रूपमित्यर्थः खलु। नाम गर्गस्य पञ्चमादौ पञ्चमादीनां तत्र युवसंज्ञा इति उक्ता खलु। तत्र जीवति द्वंशे युवा इति अस्माभिः पठितमेव। अतः गर्गस्य पञ्चमादौ यूनि गार्ग्यशब्दात् गोत्रे, नाम गार्ग्यशब्दः यः अस्ति गोत्रसंज्ञकः, तस्मादेव ञञन्तात्, गार्ग्य इति शब्दे गर्गशब्दात् ञञ् प्रत्ययः क्रियते गोत्रापत्यार्थे इति वयं जानीमः। अतः यञन्तात् फकि केन, ञञोश्च इत्यनेन, एवं खलु। अतः गार्ग्य आयन, तत्र गार्ग्य आयन इत्यवस्थायां तद् भत्वात् अकारलोपादिकं विधाय गार्ग्यायन, ततः णत्वं भवति, गार्ग्यायण इति प्रयोगः सिद्ध्यति इत्यर्थः। एवं किल। अग्रे कथयति किं तत् पश्यामः। स्त्रियां युवसंज्ञानिषेधस्य प्रयोजनं दर्शयति। पठितं किल अस्माभिः। नाम स्त्रियां सर्वथा युवसंज्ञायाः निषेधस्य तत्र निषेधस्य युवसंज्ञायाः एव निषेधः उच्यते, अथवा युवसंज्ञायाः निषेध एव उच्यते। स च निषेधः यः उच्यते तस्य प्रयोजनमत्र दर्श्यते। किं स्त्रियामिति मूले पश्यन्तु। स्त्रियां गोत्रत्वात् एक एव प्रत्ययः इति। नाम योगसंज्ञा न भवति इति कृत्वा योगसंज्ञां निमित्तीकृत्य सः प्रत्ययः अपि तत्र उपस्थितः न भवति। पश्यन्तु, पञ्चमादियुवतीनां युवसंज्ञाविरहेण, नाम पञ्चमस्थाने प्रथमपुरुषः यः वर्तते तस्य पञ्चमस्थाने विद्यमाना या वर्तते काचित् स्त्री, एवं खलु।
तस्याः यो संज्ञा न भवति खलु। अतः कथयति यो संज्ञा विरहेण गोत्रत्वात्, नाम तस्याः गोत्रसंज्ञा एव केवला अवशिष्यते। एको गोत्रे इति नियमात्, एको गोत्रे इति नियमात् गार्गी, गार्गी इत्येव भवति, गार्गी इत्येव रूपं भवति इत्यर्थः। न तु गार्ग्यायणी इति रूपमित्यर्थः। नाम गार्ग्यायणी इति रूपं न भवति गोत्रापत्यार्थे। अनन्तरापत्यार्थे वा ततोपि अनन्तरापत्यार्थे वा युव संज्ञास्थाने उपविष्टाः भवन्ति ये पुरुषाः, येषां यो संज्ञा उच्यते। तत्र विद्यमानाः याः युवत्यः पञ्चमस्थानादारभ्य, मूलपुरुषात् पञ्चमस्थानादारभ्य याः युवत्यः वर्तन्ते, यद्यपि तासां यो संज्ञा नास्ति सत्यम्, एवं खलु, तत्र सर्वत्रापि एकमेव रूपं किं, गार्गी इत्येव। गार्ग्यायणी इति तु न भवति। कुतः? यतः स्त्रियां यो संज्ञा एव न भवति इति। तादृशः स च अर्थः कुतः लब्धः? योगविभागसामर्थ्यात् लब्धः। यतः योगविभागः तत्र इष्टनिवृत्त्यर्थं भवति, अनिष्टनिवृत्त्यर्थं भवति, इष्टसाधनार्थं च भवति इति अस्माभिः पौनःपुन्येन सर्वत्र पठितमेव। एवं किल। अग्रे किं कथयति तत् पश्यामः। गर्गस्य पञ्चमादौ योनि गार्ग्यशब्दात् गोत्रयन्तात् भगे गार्ग्यायण, एतत्तु पठितं। स्त्रियां यो संज्ञा निषेधस्य प्रयोजनं दर्शति इत्यपि पठितं। पञ्चमादियोजनां यो संज्ञाविरहेण गोत्रत्वात् एकगोत्रेति नियमात् गार्गी इत्येव भवति। एतावत् पर्यन्तं पठितम्। अग्रे किं पठति तद् किं वदति तत् पठामः। न तु गार्ग्यायणीति रूपमित्यर्थः। अस्तु, अग्रे पश्यन्तु। स्त्रीभिन्ने योनि गोत्रात् एव इत्यर्थाश्रयणे तु पूर्वपक्षेण एकेन एव वाक्येन सर्वस्य सूत्रस्य अर्थः वक्तव्यः इति खलु कश्चन पक्षः उत्थापितः। तस्यैव पक्षस्य निरासः अत्र अस्ति क्रियमाणः। नाम तथा रीत्या सूत्रार्थः उच्यते चेत् तत्र असङ्गतिः भवति भोः इति। तदेव उच्यते। स्त्रीभिन्ने योनि गोत्रात् एव इति अर्थाश्रयणे तु यो संज्ञया गोत्रसंज्ञायाः बाधात्, नाम तथा चेत् यो संज्ञा तु गोत्रसंज्ञायाः अपवादसंज्ञा भवति। अतः यो संज्ञया गोत्रसंज्ञायाः बाधात् एको गोत्रे इत्यस्य अप्रवृत्तेः, नाम गोत्रसंज्ञा एव न यदि स्थिता तर्हि एको गोत्रे इति सूत्रं कथम् उपस्थास्यति? एवं खलु, उपस्थास्यते इति आत्मनेपदे वक्तव्यम्। अस्तु, तर्हि कथयति एको गोत्रे इत्यस्य अप्रवृत्तेः, नाम तस्य प्रवृत्तिः न स्यात्, प्रत्ययमाला स्यात् इति भावः। नाम स्त्रीलिङ्गे तर्हि तत्र प्रत्ययमालायाः उत्पत्तिरिव स्यात् इत्यर्थः। सा चेयं प्रत्ययमाला नापेक्षिता, रूपं च एकमेव अपेक्षितं। किं? गार्गी इति। युवप्रत्ययार्थः यः वक्तव्यः तस्मिन् अर्थे गार्गी इत्येव तत्र प्रयोगः अपेक्षितः। एवं किल। अतः गर्गस्य पञ्चमादिस्थानेषु यः वर्तते प्रपौत्रस्यापि पुत्र्यः अग्रे, तासां तावत् तत्र गोत्रसंज्ञा एव भवति, यो संज्ञा न भवति। यो संज्ञाकारणात् गोत्रसंज्ञायाः बाधः यथा न स्यात्, गोत्रसंज्ञायाः बाधे सति एको गोत्र इति सूत्रस्य प्रवृत्तेः अभावः यथा न स्यात्, यतोहि एकस्याः एव प्रकृतेः एकः एव प्रत्ययः भवतु, एतदर्थम् एको गोत्रे इत्यस्य सूत्रस्य अपेक्षा अस्ति। अतः एव तत्र अस्त्रियाम् इति सूत्रे विद्यमानस्य निषेधयुक्तस्य पदस्य तत्र न स्त्रियाम् इत्येव अर्थः उच्यते। क्षन्तव्यः, स्त्रियां
युवसंज्ञा न भवति इत्येव अर्थः उच्यते, न तु न स्त्रियाम् अथवा स्त्रीभिन्ने गोत्रशब्दे इत्यादि अर्थः तत्र नैव क्रियते इति कश्चन विशेषः एतत् सूत्रगतः। समीचीनम्। इतः परं वयम् अग्रिमं सूत्रं पठिष्यामः। सूत्रमस्ति अत इङ् इति। तत्र वयं जानीमः एव, अष्टाध्यायी क्रमम् अनुसृत्य वयं पठन्तः स्मः। विशिष्य एतानि सर्वाणि अपि सूत्राणि यथा समर्थानां प्रथमाद्वा इत्यतः आरभ्य अग्रे च स्त्रीपुंसाभ्यां नैसनयो भवनात् द्विगोर्लुगुणपत्ये गोत्रे लुगचि यूने लुगपक्ष्योरन्यद्रस्यां तस्यापत्यमित्यपि पठितम्, एको गोत्रे इत्यपि पठितं, गोत्राद्यून्यस्त्रियाम् इति अधुनैव पठितम्। अधुना अग्रिमं सूत्रं पञ्चनवतितमं सूत्रं भवति अत इङ् इति। सूत्रं तत्र सूत्रे पदद्वयं वर्तते। प्रथमं पदं तावत् अतः इति पञ्चमी विभक्तेः एकवचनं तत्र भवति। द्वितीयं च तत्र इङ् इति इङ् इति प्रथमाविभक्तेः एकवचनान्तं भवति विधीयमानम्। तस्यापत्यम् इत्यस्य अनुवर्तनमत्र भवति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एते सर्वे अपि तत्र यथायथम् अनुवर्तन्ते एव। एवं खलु। अस्तु, व्याख्याता कथम् अस्मान् एतस्य सूत्रस्य व्याख्याने प्रवेशयन् अस्ति इति पश्यामः। कथयति प्रातिपदिकात् इत्यधिकृतम् उक्तमेव। ततश्च अताविशेष्यते। प्रातिपदिकात् इति यत् पञ्चम्यन्तम् आगतं तत् अताविशेष्यते, नाम अतः इति अत्र यत् पञ्चम्यन्तं वर्तते तेन विशेष्यते इत्यर्थः। तदन्तविधिः नाम येन विधिस्तदन्तस्य, अतः अदन्तात् प्रातिपदिकात् इति एतादृशः, अथवा अदन्तं यत् प्रातिपदिकं तस्मात् इति एतादृशः अर्थः अग्रे लप्स्यते इत्यर्थः खलु। तदाह किमाह अदन्तं यत् प्रातिपदिकमिति। मूले पश्यन्तु, अदन्तं यत् प्रातिपदिकं तत् प्रकृतिकात् षष्ठ्यन्तात् इञ स्यात् अपत्ये अर्थे इति। अदन्तं यत् नाम तादृशं प्रातिपदिकं यस्य प्रातिपदिकस्य अन्ते अकारः भवति, तत् प्रकृतिकात् खलु। षष्ठ्यन्तात् नाम तादृशं षष्ठ्यन्तं यस्य षष्ठ्यन्तस्य प्रकृतिः अकारान्ता भवति, तादृशात् प्रातिपदिकात् इञ प्रत्ययः भवति अपत्यार्थे। एवं खलु। अपत्यं नाम तेन अनन्तरापत्यमपि अत्र ग्राह्यं, गोत्रापत्यमपि ग्राह्यं, यून्यपत्यमपि ग्राह्यं। तत्सर्वमपि अस्माभिः अत्र बुद्धौ स्थापनीयं। तत्र तत्र विशेषविधिसामर्थ्यात् ये ये प्रत्ययाः विहिताः ते सर्वेपि अत्र ग्राह्याः। एवं किल। यून्यपत्यग्रहणविषये तत्र ज्ञातव्यं, गोत्रप्रत्ययान्तादेव युवसंज्ञकः प्रत्ययः भवति इत्यपि बुद्धौ स्थापनीयम्। अस्तु, किं कथयति व्याख्याता अग्रे। तस्यापत्यम् इत्यनुवृत्तं समर्थानां प्रथमाद्वा इति च। तस्यापत्यम् इत्यस्य अनुवर्तनं भवति इति उक्तमेव पूर्वं। समर्थानां प्रथमाद्वा इति यः अधिकारः वर्तते सोऽपि सर्वत्र यथा पूर्वं गच्छत्येव। अग्रे कथयति ततश्च प्रथमोच्चारित तच्छब्दबोधितात्। एवं किल। प्रथमोच्चारित तच्छब्दबोधितात् प्रातिपदिकात् इति लब्धम्। एवं किल।
नाम सूत्रे प्रथमोच्चारितः यः शब्दः, एवं किल, प्रथमोच्चारित तच्छब्दबोधितात्, नाम तेन शब्देन यः निर्दिष्टः, तद्धितस्य विग्रहवेलायाम् अयं विषयः तस्यापत्यमित्यत्र चर्चितः अस्ति। तादृशात् प्रातिपदिकात् इति लब्धं समर्थानां प्रथमाद् वा इत्यत्रापि चर्चितः अस्ति एष विषयः। अतः एतादृश अर्थः अत्र उपलब्धो भवति इत्यर्थः, एवं किल। अग्रे कथयति, सुबन्तात् तद्धितोत्पत्तिः इति सिद्धान्तात्, एवं किल। अयं सिद्धान्तः अपि पूर्वं प्रतिपादितः वर्तते। नाम तद्धितोत्पत्तिः सर्वदा सुबन्तादेव भवति, शुद्धात् प्रातिपदिकात् तु न भवति इति। पश्चात् सः सुप् लुप्यते इति विषयः भिन्नः। सुबन्तात् तद्धितोत्पत्तिसिद्धान्तात् सुबन्तादिति लभ्यते, नाम सुबन्तात् इत्यस्य तत्र लाभः, नाम अयमर्थः तत्र प्राप्तः भवति। लाभो नाम प्राप्तिः। सुप् च इह उपस्थितात्, उपस्थितत्वात् षष्ठी एव विवक्षिता इति। नाम तस्यापत्यम् इति खलु अनुवर्तनं, तस्य इति षष्ठ्यन्तम्। अतः सुप् यः वर्तते अत्र, सः सुप् षष्ठी एव विवक्षिता। षष्ठी का वर्तते, सुपामेव खलु समुदायः, वा न वा? ङस् ओस् आम्, एते त्रयः सुब्रूपा एव किल, नाम सुप इति नाम्नैव खलु व्यवह्रियन्ते। अतः प्रकृते षष्ठी एव विवक्षिता, नाम षष्ठ्यन्तात् सुबन्तात् इत्यर्थः एव। कुतः तस्यापत्यम् इत्यत्र प्रथमोच्चारितं यत् पदं तस्य इति, तत् षष्ठ्यन्तम् इति कृत्वा, एवं खलु। अग्रे कथयति, तथा च षष्ठ्यन्तात् प्रातिपदिकात् इति लभ्यते, नाम एतादृशः सूत्रार्थः लभ्यते। नाम किमन्तात् प्रातिपदिकात्, यत् प्रातिपदिकं षष्ठ्यन्तं भवति, नाम यस्य प्रातिपदिकस्य अन्ते षष्ठीविभक्तिस्थः कश्चन प्रत्ययो भवति इति लभ्यते। नाम इति एतादृशः सूत्रार्थः तत्र प्राप्तो भवति इत्यर्थः, एवं किल। अग्रे कथयति, यद्यपि प्रातिपदिकं न षष्ठ्यन्तं, वा न वा? प्रातिपदिकं कदापि षष्ठ्यन्तं न भवितुमर्हति। प्रातिपदिकं तु अकारान्तं वा ईकारान्तं वा उकारान्तं वा ऋकारान्तं वा एवं रीत्या भवति, एवं खलु। कुतः नाम षष्ठ्यन्तं कुतो न भवति इति चेत् कथयति, प्रत्ययग्रहणपरिभाषया प्रकृतिप्रत्ययसमुदायस्यैव लाभात् इति, एवं किल। नाम प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणं, प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति खलु उच्यते। तर्हि तत्र प्रातिपदिकं यद्भवति तत्तु षष्ठ्यन्तं सुतरां न भवितुमर्हति। यतः षष्ठ्यन्तं यदि वक्तव्यं तर्हि तत्र विभक्तेः अपि परिगणनं कर्तव्यम्। अतः विभक्त्यन्तं तु किं भवति, पदं भवति, तत्तु प्रातिपदिकं न भवति, वा न वा? अतः प्रकृत्ययोः समुदायः एव तत्र गृह्यते। अतः प्रातिपदिकं षष्ठ्यन्तं न भवति, पदं षष्ठ्यन्तं भवति। तर्हि कथं प्रातिपदिकं षष्ठ्यन्तम् इति व्यवहारः इति यद्यपि इति कृत्वा काचित् जिज्ञासा उत्थापिता वर्तते अत्र व्याख्यात्रा। तर्हि तत्र उच्यते, तथापि प्रातिपदिकप्रकृतिक षष्ठ्यन्तात् इत्यर्थो विवक्षितः। नाम अत्र विवक्षा का वर्तते, प्रातिपदिकप्रकृतिकषष्ठ्यन्तात्, नाम तादृशं षष्ठ्यन्तं पदं यस्य षष्ठ्यन्तस्य पदस्य तत्र अकारान्तं प्रातिपदिकं भवति, तादृशात् प्रातिपदिकात् अथवा तादृश अकारान्तप्रकृतिकात् प्रातिपदिकात् अत्र प्रत्ययो भवति इत्येव अर्थः तत्र विवक्षितः इति तत्र उच्यते, एवं किल। तदाह किमाह, तत् प्रकृतिकात् षष्ठ्यन्तात्, अतः एव तत्र मनसि, नाम अतः एव एतं विषयं मनसि कृत्य
तत्र सूत्रार्थकरणसमये उक्तवान्, नाम अदन्तं यत् प्रातिपदिकं तत्प्रकृतिकात् षष्ठ्यन्तात् इति। नाम तत्प्रातिपदिकं यत् अकारान्तं वर्तते तस्मादेव, परन्तु तत्प्रातिपदिकं नाम अस्माकं कृते षष्ठ्यन्तम् अपेक्षितं। नाम तस्मात् षष्ठीविभक्तिः अपि तत्र उत्पन्ना जाता स्यात्। षष्ठ्यन्तात् प्रातिपदिकादेव, नाम षष्ठ्यन्तं यत् पदं वर्तते तस्य षष्ठ्यन्तस्य या प्रकृतिः वर्तते अकारान्ता, तादृश अकारान्तायाः प्रकृतेरेव तत्र इञ प्रत्ययः अपत्यार्थे भवतु इत्युच्यते। एवं किल? अतः तत्र एवं रीत्या सूत्रार्थः क्रियते। इतोपि स्पष्टता उदाहरणे भविष्यति। यद्यपि असकृत् बहूनि उदाहरणानि तत्र अस्माभिः वर्तन्ते साधितानि पूर्वं, तथापि अधुना विषयः एषः स्पष्टतां भविष्यति यदा वयम् अग्रिमम् उदाहरणं साधयिष्यामः, तत्र विषयस्य च स्पष्टता भविष्यति। दाक्षिरिति उदाहरणं दत्तं खलु, दाक्षिः इति किमुच्यते? दक्षस्यापत्यम् इति विग्रहः, लौकिकविग्रहः एषः। दक्षस्य अपत्यम् अग्रे कथयति इञ, नाम इञ इति प्रत्ययात् पूर्वम् अन्यापि खलु काचित् प्रक्रिया वर्तते। दक्षस्यापत्यमिति लौकिकविग्रहः। अलौकिकविग्रहः खलु स्थापनीयः। दक्ष ङस् इञ, समीचीनं। ततः परम् अत्र कृत्तद्धितसमासाश्च इत्यनेन तद्धितप्रत्ययान्तत्वात् प्रातिपदिकसंज्ञा उच्यते। प्रातिपदिकसंज्ञायां तत्र जातायां सुबोधातुप्रातिपदिकयोः इत्यनेन सुबन्तस्य लोपो भवति। अतः तत्र दक्ष इञ, अपि च सुबन्तात् यदि तद्धितोत्पत्तिः न स्यात् तर्हि का अनिष्टता इत्यस्मिन् विषये अस्माभिः पूर्वं प्रतिपादितं वर्तते। तर्हि आदिवृद्धिः भवति। नाम दक्ष इत्यत्र आदिस्वरः यः वर्तते, दकारोत्तरवर्ती अकारः, तस्य स्थाने आ इति वृद्धिः भवति। अतः दाक्ष इति जायते। ततः यस्य इत्यनेन अकारलोपः भवति। नाम दाक्ष इत्यत्र विद्यमानः षकारोत्तरवर्ती यः अकारः तस्य लोपो भवति। दाक्षि सुप्रत्ययः सस्य रुत्वविसर्गे सति दाक्षिः इति रूपं सिद्धं भवति। एवं खलु? एवमेव अन्येपि ये केऽपि अकारान्ताः भवन्ति शब्दाः, तेभ्यः शब्देभ्यः अकारान्तेभ्यः सर्वेभ्यः इञ इति प्रत्ययः अपत्यार्थे भवितुमर्हति यदि तत्तत् अकारान्तात् शब्दात् विशेषः कश्चन विधिः नोक्तः भवति तर्हि। एवं खलु? अतः तत्र दाक्षिः इति प्रयोगः सिद्धः भवतु। अग्रे किं कथयति व्याख्याता? प्रदीयतां दाशरथाय मैथिली इति तु आर्षं तस्यापत्यम् इत्यत्र निरूपितं। नाम तस्यापत्यमिति सूत्रपठनवेलायाम् अस्माभिः तत्र अस्य प्रयोगस्य आर्षत्वात् सिद्धिः, कस्य प्रयोगस्य? दाशरथाय इत्यस्य आर्षत्वात् सिद्धिः उक्ता। यद्यपि तत्र दाशरथाय चतुर्थी अस्ति खलु, दाशरथये इति खलु वक्तव्यं, परन्तु कविना प्रयुक्तं, कविश्च आर्षकोटौ अन्तर्भाव्यते, सः विशिष्टः कविः इति कृत्वा आर्षत्वात् एतादृशस्य रूपस्य साधुत्वं कथञ्चित् उच्यते। अस्मादृशाः आधुनिकाः तु एवं पाणिनिं ऋषिम् उल्लङ्घ्य गन्तुं न शक्नुमः।
अस्तु, अग्रे कथयति। प्रातिपदिकग्रहण अननुवृत्तौ तु प्रातिपदिकात् इति अनुवर्तनं यदि न कुर्मः तर्हि किं स्यात् तदुच्यमानम् अस्ति। प्रातिपदिकग्रहण अननुवृत्तौ नाम प्रातिपदिकात् इति यः ज्ञाप्रातिपदिकात् इति यः अधिकारः भवति, तस्मात् प्रातिपदिकात् इत्यस्य अनुवर्तनं यदि न स्वीक्रियेत तर्हि तु अदन्तात् षष्ठ्यन्तात् इति लभ्येत इति। तर्हि कथं सूत्रार्थः? अदन्तात् षष्ठ्यन्तात् नाम षष्ठ्यन्तमपि अपेक्षितं, परन्तु तत् षष्ठ्यन्तम् अदन्तमपि अपेक्षितं, तस्मात् इति लभ्येत। नाम तस्मात् किं भवेत्? इञ इति प्रत्ययः स्यात्। पुनश्च प्रातिपदिकान्न स्यात् इत्यपि आपत्तिः अस्ति खलु। प्रातिपदिकात् इञ न स्यात् इत्यपि आपत्तिः अस्ति एव, सापि आपत्तिः जायेत एव। यतः रामस्य इति, रामस्य इति षष्ठ्यन्तं वर्तते, न तु राम इति षष्ठ्यन्तं वर्तते, अथवा दक्षस्य इति षष्ठ्यन्तं वर्तते, न तु दक्ष इति षष्ठ्यन्तं वर्तते इति स्मर्तव्यम्। एवं खलु। अतः दक्षस्य इति षष्ठ्यन्तात् इञ प्रत्ययः स्यात्। दक्षस्य इत्यस्मात् इञ खलु, दाक्षस्यः इति अनिष्टः प्रयोगः स्यात्। दाक्षस्यः इति अनिष्टः प्रयोगः स्यात्। अपि च किं कथयति? अदन्तात् षष्ठ्यन्तात् इति लभ्येत, तथा च दक्षयोः अपत्यं दाक्षिः इति न सिद्ध्येत्। एवं खलु। दक्षयोः अपत्यं, दक्षयोः इति तादृशं षष्ठ्यन्तं वर्तते यत् अकारान्तं नास्ति, वा न वा? दक्षयोः इति षष्ठीविभक्तेः द्विवचनम् अस्ति। अत्र अन्ते विसर्गः श्रूयते, विसर्गाच्च पूर्वम् ओकारः श्रूयते, अकारान्तता तु सूत्रान्न श्रूयते। अतः अस्मात् तद्धितोत्पत्तिः न स्यात्, इञ इति प्रत्ययस्य उत्पत्तिः न स्यात्। उत्पत्तिः स्यात् चेदपि अनिष्टता स्यात्। अथवा षष्ठ्यन्तम् अदन्तात् षष्ठ्यन्तात् इति यत् पूर्वमुक्तं, तथा उक्ते सत्यपि तत्र यदि सुपोधातुप्रातिपदिकयोः इत्यनेन ङसः लोपं कृत्वा पश्चात् दक्ष इत्येव विशिष्यते दाक्षीति रूपं साधयितुं शक्नुमः इति यदि कथयेम, तर्हि सापि व्यवस्था या वर्तते सा तत्रैव प्रवर्तेत यत्र प्रातिपदिकं नैव, यत्र अदन्तं षष्ठ्यन्तं किमपि स्यात्। तत् प्रातिपदिकमिति नास्ति अधुना। कुतः? यतः अयं सर्वोऽपि विचारः प्रातिपदिकग्रहणस्य अननुवृत्तौ क्रियमाणः वर्तते। एवं खलु। यदा तस्य अनुवृत्तिः न भवति तादृश अवस्थायां क्रियमाणः वर्तते अयं सर्वोऽपि विचारः। एवं खलु। तथा चेत् दक्षयोः अपत्यम् इत्यत्रापि सुपोधातुप्रातिपदिकयोः इत्यनेन ओसः यद्यपि लुक् भविष्यति, तथापि षष्ठ्यन्तं यद्वर्तते तत्तु न खलु अकारान्तं। षष्ठ्यन्तं किं वर्तते? दक्षयोः इति षष्ठ्यन्तं, तदकारान्तं न, पश्चात् तस्य लोपः स्यान्नाम। अतः तस्मात् इञ प्रत्यये एव न स्यात्। अतः प्रातिपदिकात् इति इत्यस्य अत्र अनुवर्तनम् अस्माभिः निश्चप्रचं कर्तव्यमेव इत्यर्थः। तस्य अनुवर्तनं विना अत्र कार्यं नैव शक्यं साधयितुम् इत्युच्यते। एवं किल। इति एतावान् विशेषः अत इञ इति सूत्रगतः उक्तः ग्रन्थकारेण। इदानीं वयम् अग्रिमं सूत्रं गच्छामः, अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति तत्र बाफादिभ्यश्च इति। सूत्रे पदद्वयम् अस्ति, बाफादिभ्यः इत्येकं, च इति अपरम्। तत्र
बाह्वादिभ्यः इति इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। बाहु आदिः येषां ते बाह्वादयः, तेभ्यः बाह्वादिभ्यः च इति अव्ययपदं भवति। एवं खलु। अत्र अत इञ इत्यस्मात् इञ इति अनुवर्तते, तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतेषां च अनुवर्तनम् अस्त्येव। तत्र बाह्वादिः कश्चन गणः, व्याख्यातारं पश्चात् पश्यामः। आदौ अस्माकं यथा पूर्वमपि सर्वत्र भवति एव अनुरोधः, वयं तत्तद्गणे उपस्थिते तत्तद्गणस्य शब्दानां पाठम् एकवारम् अवश्यं कुर्मः। गणे सूत्राणि कानिचन आगतानि भवन्ति यदि, तेषां च एकवारं पठनं श्रवणं वा नूनं निश्चप्रचमेव कुर्मः। अतः तत्र अहं शब्दान् पठामि, भवन्तः ध्यानेन पश्यन्तु अथवा शृण्वन्तु। बाहु, उपबाहु, उपवाकु, निवाकु, शिवाकु, वटाकु, उपनिन्दु, उपविन्दु, वृषली, वृकला, चूडा, बलाहका, मूषिका, कुशला, भगला, छगला, ध्रुवका, सुमित्रा, ध्रुवका यदनन्तरं धुवका इत्यपि अस्ति, रेफरहितमपि अस्ति। धुवका, ततः सुमित्रा, दुर्मित्रा, पुष्करसद्, अनुहरत्, देवशर्मन्, अग्निशर्मन्, भद्रशर्मन्, सुशर्मन्, कुनामन्, सुनामन्, पञ्चन्, सप्तन्, अष्टन्, अभितौजसः सलोपश्च इति गणसूत्रं प्रतीयते। अस्तु। सुधावत्, उदञ्चु, शिरस्, माष, शराविन्, मरीचि, क्षेमवृद्धिन्, शृङ्खलतोदिन्, खरनादिन् इति, नगरमर्दिन्, प्राकारमर्दिन्, लोमन्, अजीगर्ता, कृष्ण, युधिष्ठिर, अर्जुन, साम्ब, गद, प्रद्युम्न, राम, उदङ्क, उदकः संज्ञायाम् इति गणसूत्रं। ततः सम्भूयोऽम्भसोः सलोपश्च इत्यपि गणसूत्रस्यैव प्रपञ्चः। आकृतिगणोऽयं तेन सात्वकिः, जाङ्घिः, ऐन्दर्शमिः, आजधेनविः इत्यादि इति बाह्वादयः। एवं रीत्या बाह्वादिगणः एषः भवति। अस्तु। सूत्रकारेण एव पाणिन्याचार्येण एव गणपाठोऽपि रचितः इति कृत्वा नूनं जीवने अस्माभिः एकवारं वा अथवा तत्तत्सूत्रपठनवेलायां तत्तत्सूत्रसम्बन्धः गणपाठः अवश्यम् अवलोकनीय एव इति कश्चन अस्माकं सङ्कल्पः अवश्यं भवतु। अस्तु, इदानीं व्याख्यातारं पश्यामः। किं कथयति? अपत्ये इञ इति च शेषः, नाम तस्यापत्यम् इत्यतः अनुवर्तते इति उक्तमेव खलु, इञ इत्यपि अनुवर्तते इत्यपि उक्तमेव खलु, अतः तस्य अयं शेषः इति। अग्रे कथयति? बाहविः इति, नाम मूले सूत्रार्थो न कृतः, यतः सूत्रार्थे नास्ति विशेषः, सूत्रार्थः स्पष्टः एव। नाम अपत्यादिगणपठितेभ्यः शब्देभ्यः क्षन्तव्यः, बाह्वादिगणपठितेभ्यः शब्देभ्यः तत्र अपत्यार्थे इञ इति प्रत्ययो भवति इति। अदन्तात् प्राप्तिः नासीत् इति कृत्वा अदन्तभिन्नाः शब्दाः येभ्यः इञ इति प्रत्ययः अपेक्षितः अपत्यार्थे, ते शब्दाः अत्र सूत्रकारेण सङ्कलिताः। अतः
तत्र साक्षात् उदाहरणमेव दत्तं बाहविः। प्रथमः एव शब्दः खलु बाहु इति। कथयति अग्रे बाहुर्नाम कश्चिद् ऋषिः। बाहुः इति कस्यचित् ऋषेः नाम वर्तते। कथयति अथ ऋषयः इत्यधिकृत्य बाहविर्गार्ग्यगौतमौ इत्याश्वलायनसूत्रे दर्शनात् इति। वेदाङ्गसूत्रेषु नाम आश्वलायनसूत्रेषु तत्र एवं रीत्या प्रसङ्गः दृश्यते। तत्र कश्चन अधिकारः कृतः, अथ ऋषयः अथवा ऋषयः इति अधिकारः कृतः। तस्मिन् अधिकारे ते ऋषयः परिगणिताः। तत्र बाह्विर्गार्ग्यगौतमौ इति एतावत्पर्यन्तं तत्र नाम ऋषीणां नाम तत्र ऋषीणां नामसु इदमपि दृश्यते इति। किं बाहविः एवं खलु। अतः तत्र उच्यते बाहोरपत्यम् इति विग्रहः उच्यते। कस्य? बाहविः इत्यस्य। तत्र यद्यपि इतोपि स्पष्टतार्थं यद्यपि अस्माभिः आश्वलायनसूत्रमेव द्रष्टव्यं, यतः अत्र व्याख्याता किं कथयन्नस्ति, बाहुर्नाम कश्चित् ऋषिः इति कथयन्नस्ति। तर्हि तत्र कथयति ऋषयः इत्यधिकृत्य बाहविर्गार्ग्यगौतमौ नाम एतावत्पर्यन्तं मध्ये ऋषिनामानि पठितानि, तत्रैव कदाचित् बाहु इति ऋषिनामपि पठितं स्यात्। यद्यपि बाहविः इत्यपि पठितमेव अस्ति, बाहविः अपि कश्चन ऋषिरेव स्यात्, अस्ति एव। बाहुः इत्यपि ऋषिः स्यात्, यस्य विषये व्याख्याता कथयन्नस्ति। अतः अधिकस्पष्टतार्थं तु आश्वलायनसूत्रपाठक्रमः सकृत् द्रष्टव्यः। एवं खलु। तर्हि बाहुशब्दात् अदन्तत्वाभावात् अत इञ इत्यस्मात् इञ इति न प्राप्तः इति कृत्वा बाह्वादिभ्यश्च इत्यनेन इञ भवति इति कृत्वा अग्रे कथयन्नस्ति नाम इञ इति प्रत्ययो भवति इत्यर्थः। तदनन्तरं का स्थितिः जायते? बाहु इञ आदिवृद्धिः यद्यपि आ इत्येव भवति, आ इत्येव आदौ अस्ति, बकारात् परः आकारः, परन्तु पर्जन्यवलक्षणप्रवृत्त्या तस्य वृद्धेः वृद्धिविधानमेव। अन्यत्र तु चारितार्थ्यम् अस्ति, अत्र चेत् चारितार्थ्यं तथा न दृश्यते। तथापि अग्रे कथयति ओर्गुणः। समासेषु ओर्गुणः इति सूत्रम् अस्माभिः पठितमेव। तत्र बाहु इत्यत्र विद्यमानः यः हकारोत्तरप्रति उकारः, तस्य गुणत्वेन ओकारः आगत्य तिष्ठति तस्य स्थाने। अतः बाहो अवादेशः बाहव न इ इति इञः इ इति खलु अवशिष्टं। बाहव इ मेलनेन बाहवि सुप्रत्ययः सस्य ऋत्विसर्गे सति बाहविः इति प्रयोगः भवति सिद्धः इति अस्माभिः कश्चन विशेषः अत्र ज्ञातव्यः। अग्रे रूपं कथयति औडुलोमिः इति। उपरि पश्यन्तु, तत्र व्याख्याता कथयति उडुलोम्नः अपत्यम्। अस्य बहुवचनस्य रूपम् अस्माभिः पूर्वं चर्चितं वर्तते। किं कथयति? उडुलोम्नः अपत्यम् इति विग्रहः। एवं रीत्या अत्र विग्रहः क्रियते। तर्हि उडुलोमन् नकारान्तः शब्दः इञन्, नस्तद्धिते इति टिलोपः, नस्तद्धिते इति सूत्रमपि पठितं वर्तते। अतः उडुलोमन् इत्यत्र विद्यमानः यः अन् इति टिभागः तस्य लोपो भवति। अतः उडुलोम इ आदिवृद्धिः, औडुलोम इ औडुलोमि। तदेव अग्रे कथयति आदिवृद्धिः अदन्तत्वाभावात् प्राप्तिः, नाम अदन्तत्वाभावात् तत्र प्राप्तिरेव नासीत् इति कृत्वा तत्र एतेन इयं प्रत्यये सति औडुलोमिः इति रूपस्य सिद्धिर्जायते। एवमेव भवन्तः गणपाठे पठितेषु शब्देषु एकैकं शब्दं गृहीत्वा इयं प्रत्ययम् इति कुर्वन्ति, तर्हि तेषां रूपाणां सिद्धिः कर्तुं शक्यते। यथा द्वितीयः शब्दः अस्ति उपबाहु।
तत्र औपवाहविः इति रूपं भविष्यति। तदनन्तरम् उपवाकु औपवाकविः, निवाकु नैवाकविः, शिवाकु शैवाकविः, सर्वत्रापि गुणः और गुणः इत्यनेन गुणः भविष्यति, अवादेशश्च। वटाकु वाटाकविः, औपनिन्दविः, औपविन्दुभिः, वार्षलिः, वार्कलिः, चौडिः, चूडायाः अपत्यं चौडिः, बालाकिः, मौशिकिः, कौशलिः, एवं रीत्या सर्वाणि अपि पदानि पठितानि शब्दस्वरूपाणि आदाय इयं प्रत्ययं विधाय वयमेवं रीत्या तत्र अस्मिन् गणे पठितानां शब्दानाम् अन्येषामपि अपत्यार्थे रूपं ज्ञातुं शक्नुमः। अद्यतनपाठे एतावदेव भवतु मित्राणि। वयम् अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। एवञ्च तत्थितप्रकरणस्य अस्य एषः 15 पाठः समाप्तिं गच्छति। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। आं तत्र तद्धितप्रकरणे अपि अपत्याधिकारप्रकरणस्य 15 पाठः एषः। नमः सर्वेभ्यः।